अष्टषष्टितमः सर्गः सर्गं 68 सीता समाश्वासन कथनम्। अथाहमुत्तरं देव्या पुनरुक्तः स सम्भ्रमः तव स्नेहानरव्याघ्र सौहार्दादनुमान्य वै एवं बहुविधं वाच्यो रामो दाशरथिस्त्वया यथा मामाप्नुयात् शीघ्रं हत्वा रावणमाहवे यदि वा मन्यसे वीर वसैकाहमरिन्दम कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि मम चाप्यल्पभाग्यायाः सान्निध्यात् तव वीर्यवान् अस्य शोकविपाकस्य मुहूर्तं स्याद्विमोक्षणं गते हि त्वयि विक्रान्ते पुनरागमनाय वै प्राणानामपि सन्देहो मम स्यान्नात्र संशयः तवादर्शनजः शोको भूयो मां परितापयेत् दुःखाद्धुःखपराभूतां दुर्गतां दुःखभागिनीम् अयं च वीरसन्देहः तिष्ठतीव ममाग्रतः सुमहां त्वत्सहायेषु हरिवृक्षेषु हरीश्वर कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हर्यक्षसैन्यानि तौ वा नरवरात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्ति स्याद्वैनतेयस्य तव वा मारुतस्य वा तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानं ब्रूहि कार्यविदाम्बर काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरज्ञ यशस्यस्ते बलोदयः बलैः समग्रैर्यदि मां हत्वा रावणमाहवे विजयी स्वां पुरीं रामो नयेत्तत् स्यात् यशस्करं यथाहं तस्य वीरस्य वनादुपधिना हृता रक्षसा तद्भयादेव तथा नार्हति राघवः बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवत्याः वशूरस्य तथा त्वमुपपादय तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्याहं ततः शेषं वाक्यमुत्तरमब्रवं देवि हरिवृक्षसैन्यानाम् ईश्वरः प्लवतां वर सुग्रीवसत्त्वसम्पन्नः तवार्थे कृतनिश्चयः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाता निदेशे हरयस्थिताः येषां नोपरि नाधस्तान् न तिर्यक्सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमिततेजसः असकृत्तैर्महाभागैः वानरैर्बलदर्पितैः प्रदक्षिणीकृता भूमिः वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चिन् नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हीतरे जनाः तदलं परितापेन देवि मन्युर्व्यपैतुते एकोत्पातेन वै लङ्कां येष्यन्ति हरियूतपाः मम पृष्ठगतौ तौ च चन्द्रसूर्या विवोदितौ त्वत्सकाशं महाभागे नृसिंहावागमिष्यतः अरिग्नं सिंहसङ्काशं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानाम् अचिरात् श्रोष्यसि स्वनम् निवृत्तवनवासं च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् ततो मया वाग्भिरदीनभाषिणा शिवाभिरिष्टाभिरभिप्रसादिता जगाम शान्तिं मम मैथिलात्मजा तवापि शोकेन तदाभिपीडिता
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशत्सहस्रिकायां संहितायां श्रीमद् सुन्दरकाण्डे 68तमः सर्गः।